सन्ति पुस्तके पदानि सन्ति पुस्तके पत्राणि सन्ति पुस्तके पत्राणि सन्ति पुस्तके पत्राणि पुस्तके अक्षराणि सन्ति मस्तके ज्ञानम् अस्ति अस्तु एकवारं सप्तमीविभक्ति अभवत् अनन्तरं विरामं ददामि पुस्तकं स्यूतः अस्ति पुस्तकं स्यूते अस्ति स्यूतं पुस्तकं स्यूते अस्ति उच्चैः वदतु उच्चैः पुस्तकं स्यूते अस्ति फलं वृक्षे अस्ति फलं वृक्षे अस्ति घटी हस्ते अस्ति कङ्कणं हस्ते अस्ति कङ्कणं हस्ते अस्ति कङ्कणानि कङ्कणानि हस्ते सन्ति सन्ति आपणः नगरे अस्ति आपणः नगरे अस्ति एकैकं वाक्यम् आपणः शाप् आपणः नगरे अस्ति फलं कुत्र अस्ति फलं वने अस्ति फलं कुत्र कुत्र अस्ति वृक्षे अस्ति फलं वृक्षे अस्ति फलम् आपणे अस्ति फलं गृहे अस्ति फलं स्यूते अस्ति सर्वत्र नास्ति तत्र अस्ति अत्र अस्ति मम उदरे अपि अस्ति जलं जलं चषके अस्ति जलं चषके अस्ति जलं कूप्याम् अस्ति कूप्यां कूपी कूप्यां चषकः नगरः नगरं नगर हस्तः वृक्षः स्यूतः मित्रं मित्रे मम मित्रे बहु सद्गुणाः सन्ति सद्गुणाः मम मित्रे बहु सद्गुणाः सन्ति एकैकं वाक्यं वदतु भवान् अहं प्रातःकाले वदतु अहं प्रातःकाले अत्र कुत्र तत्र अन्यत्र अन्यत्र एकत्र एकत्र सर्वत्र सर्वत्र अधुना दिनचर्या दिनचर्या सम्यक् अस्ति वा सम्यक् अस्ति वा क्रीडा सम्यक् अस्ति वा नास्ति क्रीडा सम्यक् नास्ति सम्यक् अस्ति योगासनं योगासनं सर्वे उच्चैः वदन्तु योगासनं
अध्ययनं स्नानं पूजा गृहकार्यं विद्यालयः क्रीडा अभ्यासः भोजनं निद्रा योगासनं अध्ययनं स्नानं पूजा गृहकार्यं विद्यालयः क्रीडा अभ्यासः भोजनं निद्रा दन्तधावनं अहं प्रातःकाले 5:00 उत्तिष्ठामि। 5:00तः 6:00पर्यन्तं योगासनं करोमि। अहं प्रातःकाले 5:00तः 6:00पर्यन्तं योगासनं करोमि। वदतु। अहं प्रातःकाले 5:00तः 6:00पर्यन्तं योगासनं करोमि। अहं 6:30 समयः अभवत् वा महोदय? समयः घटी समयः। मातरं वन्दे मातरं वन्दे मातरं सुजलां सुफलां मलयज शीतलां सस्यश्यामलां मातरं वन्दे मातरं शुभ्रज्योत्स्ना पुलकितयामिनीं फुल्लकुसुमितद्रुमदलशोभिनीं सुहासिनीं सुमधुरभाषिणीं सुखदां वरदां मातरं वन्दे मातरम्। कोटिकोटिकण्ठ कलकलनिनादकराळे कोटिकोटिभुजैः धृतधरकरवाले अबलाकेनो मायतो बले बहुबलधारिणीं नमामि तारिणीं रिपुदलवारिणीं मातरं वन्दे मातरं। तुमि विद्या तुमि धर्मा तुमि हृदि तुमि मर्मा त्वं हि प्राणाः शरीरे बाहुते तुमि मा शक्ति हृदये तुमि मा भक्ति तो मारै प्रतिमा गणी मंदिरे मंदिरे वन्दे मातरं वन्दे मातरम्।
वह्नि दुर्गा दश प्रहरणधारिणी दशप्रहरणधारिणी कमला कमलदलविहारिणी कमला कमलदलविहारिणी वाणी विद्यादायिनी वाणी विद्यादायिनी नमामि त्वां नमामि त्वां नमामि कमलां नमामि कमला अमलामतुलाम् अमलां मतुलां सुजलां सुफलां मातरम् सुजलां सुफला मातरं वन्दे मातरम् वन्दे मातरं श्यामलां सरलां श्यामलां सरला सुस्मितां भूषितां सुस्मितां भूषितां धरणीं भरणीं मातरम् भरणी भरणी मातरं वन्दे मातरम् वन्दे मातरं वन्दे मातरम् वन्दे मातरं वन्दे मातरम् वन्दे मातरं भारत माता की जय जयतु संस्कृतं जयतु संस्कृतं वन्दतं उपविश पिबरे रामरसं पिबरे रामरसं रसने पिबरे रामरसं पिबरे रामरसं रसने पिबरे